सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः पञ्चमोऽध्यायः। श्रीशुक उवाच द्वारीद्युनद्या ऋषभः कुरूणां मैत्रेयमासीनमगाधबोधं क्षत्तोपसृत्याच्युतभावशुद्धः पप्रच्छ सौशील्यगुणाभितृप्तः। विदुर उवाच सुखाय कर्माणि करोति लोको न तैः सुखं वान्यधूपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः। जनस्य कृष्णाद् विमुखस्य दैवाद् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य। तत्साधुवर्यादिशवर्त्मशं नः सम्रादितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिभूते ज्ञानं स तत्त्वादिगमं पुराणं करोति कर्माणि कृतावतारो यान्यात्मतन्त्रो भगवान् त्र्यधीशः यथा ससर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विदत्ते यथा पुनस्वेकयितं निवेश्य शेते गुहायां स निवृत्तवृत्तिः योगेश्वराधीश्वर एक एदत् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विदत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकानलोकान् सह लोकपालान् अचिक्लृपद्यत्र हि सर्वसत्त्व निकाय भेदोऽधिकृतः प्रतीतः येन प्रजानां हुतात्मकर्म रूपाभिधानां च भिदां यदत्त नारायणो विश्वसृडात्मयोनिः एतच्च नो वर्णय विप्रवर्य परावरेषां भगवन् व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नुमक्षुल्लसुखावहानां तेषामृते कृष्णकथामृतौगात् कस्तृप्नुयात्तीर्थपदोभिधानात् सत्रेषु वसूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातो भवप्रदां गेहरतिं चिनत्ति मुनेर्विवक्षुर्भगवद्गुणानां सकापि ते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्यसुखानुवादैः मतिर्गृहीतानुहरेः कथायाम् सा श्रद्धानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखाद्ययमाशु दत्ते ताञ्चोच्य शोच्यानविदोऽनुशोचे हरेः कथायां विमुखानगेन क्षिणोति देवो निमिषस्तु येषाम् आयुर्वृतावादगतिस्मृतीनां तदस्य कौशारवशर्म धातुः हरेः कथां एव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय नः कीर्तयतीर्थकीर्तेः स विश्वजन्मस्थितिसंयमार्ते कृतावतारः प्रगृहीतशक्तिः शकार कर्माण्यतिपूरुषाणि यान्यीश्वरः कीर्तयतानि मह्यम्। श्रीशुक उवाच स एवं भगवान् पृष्टः क्षत्राकौशारविर्मुनिः पुंसां निःश्रेयसार्थेन तमाह बहुमानयन्
मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वनुगृह्णता कीर्तिं वितन्वता लोके आत्मनो अतोक्षजात्मनः नैतच्चित्रं त्वयि क्षत्तः बादरायण वीर्यजे गृहीतो अनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापाद् भगवान् प्रजा संयमनो यमः भ्रातुः क्षेत्रे भुजिष्यायां जातः सत्यवती सुतात् भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादिशद् भगवान् व्रजन् अत ते भगवल्लीला योगमायोपबृंहिताः विश्वस्थित्युद्भवान्तार्ता वर्णयाम्यनुपूर्वशः भगवान् एकासेधम् अग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः स वा एष तदा दृष्टा नापश्यदृश्यम् एकराट् मीने आसन्तम् इवात्मानं सुप्तशक्तिरसुप्तदृक् सा वा एतस्य संदृष्टुः शक्तिः सदसदात्मिका माया नाम महाभाग ययेदं निर्ममी विभुः कालवृत्त्या तु मायायां गुणमय्यामदोक्षजः पुरुषेणात्मभूतेन वीर्यमादत्त वीर्यवान् ततो अभवन्महत्तत्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थं विश्वं व्यञ्जन् तमोनुदः सोऽप्यंश गुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोधात्मा विश्वस्यास्य शुश्रूषया महत्तत्वाद् विकुर्वाणाद् अहं तत्त्वं व्यजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहं तत्त्वाद् विकुर्वाणात् मनोवैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिः यतः कं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितं नभः नभसोऽनुसृतं स्पर्शं विकुर्वन्निर्ममीनिलम् अनिलोऽपि विकुर्वाणो नभसोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिः विकुर्वत्परवीक्षितम् आदत्ताम्बोरसमयं कालमायांशयो गतः ज्योतिषाम्बोऽनुसंसृष्टं विकुर्वद्ब्रह्मवीक्षितं महिं गन्धगुणामाधात् कालमायांशयो गतः भूतानां नभादीनां यद्यद्भव्यावरावरं तेषां परानुसंसर्गाद् यथा संख्यं गुणान् विदुः ये ते देवाः कला विष्णोः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः प्रोचुः प्राञ्जलयो विभुं देवावूचुः न माम ते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेतायतयोऽञ्जसोरो संसारदुःखं बहिरुत्क्षिपन्ति दातर्यदस्मिन् भवयेष जीवाः तापत्रयेणोपहता न शर्म आत्मन् लभन्ते भगवन्तवाङ्घ्रित् छायां सविद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीरैः
छन्दःसुपर्णैर्ऋषयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संरुज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् विश्वस्य जन्मस्थितिसंयमार्ते कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसां यत्सानुबन्धे सति देहगेहे ममाहम् इत्यूढदुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन् पदाब्जम् तान् वैह्य सद्वृत्तिभिरक्षिभिर्ये पराहृतान्तर्मनसः परेश अतो न पश्यन्ध्युरुगायनूनम् एते पदन्यासविलासलक्ष्म्याः पाण्येन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशयाये वैराग्यसारं प्रतिलभ्य बोधं यताञ्जसान्वीयुरकुण्ठधिष्ण्यम् तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठां त्वां येव धीराः पुरुषं विशन्ति तेषां श्रमः स्यात् न तु सेवयाति तत्ते वयं लोकसृक्षयाध्य त्वयानुसृष्टास्त्रिभिरात्मभिः स्म सर्वे वियुक्ता स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवेते यावद्बलिं ते जहरामकाले यथा वयं चान्नमधाम यत्र यतो भयेषां तयिमेहि लोका बलिं हरन्तोन्नमदन्त्यनूहाः त्वं नः सुराणामसि सान्वयानां कूटस्थाद्यः पुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमाददेशः ततो वयं सत्प्रमुखाय दर्ते बभूविमात्मन् करवाम किं ते त्वं न स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणाम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पञ्चमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।